संकटनाशन गणेश स्तोत्र। प्रणम्य शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरन् नित्यं आयुकामार्थ सिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं ताष्टमं नवमं बालचन्द्रं च दशमं तु विनायकं एकादशं गणपतिं द्वादशं तु गजाननं द्वादशेदानि नामानि त्रिसन्ध्यं यः पठन् नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभु। विद्यार्थी लभते विद्या, धनार्थी लभते धनं, पुत्रार्थी लभते पुत्रान्, मोक्षार्थी लभते गतिं। जपेत् गणपति स्तोत्रं षड्भिमानसै फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्य ब्राह्मणे वेच्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। इति श्री नारद पुराणे संकष्टनाशनं गणपति स्तोत्रं सम्पूर्णं। प्रणम्य शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरन् नित्यं आयुकामार्थ सिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं ताष्टमं नवमं बालचन्द्रं च दशमं तु विनायकं एकादशं गणपतिं द्वादशं तु गजाननं द्वादशेदानि नामानि त्रिसन्ध्यं यः पठन् नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभु। विद्यार्थी लभते विद्या, धनार्थी लभते धनं, पुत्रार्थी लभते पुत्रान्, मोक्षार्थी लभते गतिं। जपेत् गणपति स्तोत्रं षड्भिमानसै फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्य ब्राह्मणे वेच्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। इति श्री नारद पुराणे संकष्टनाशनं गणपति स्तोत्रं सम्पूर्णं। प्रणम्य शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरन् नित्यं आयुकामार्थ सिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं ताष्टमं नवमं बालचन्द्रं च दशमं तु विनायकं एकादशं गणपतिं द्वादशं तु गजाननं द्वादशेदानि नामानि त्रिसन्ध्यं यः पठन् नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभु। विद्यार्थी लभते विद्या, धनार्थी लभते धनं, पुत्रार्थी लभते पुत्रान्, मोक्षार्थी लभते गतिं। जपेत् गणपति स्तोत्रं षड्भिमानसै फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्य ब्राह्मणे वेच्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। इति श्री नारद पुराणे संकष्टनाशनं गणपति स्तोत्रं सम्पूर्णं। प्रणम्य शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरन् नित्यं आयुकामार्थ सिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं ताष्टमं नवमं बालचन्द्रं च दशमं तु विनायकं एकादशं गणपतिं द्वादशं तु गजाननं द्वादशेदानि नामानि त्रिसन्ध्यं यः पठन् नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभु। विद्यार्थी लभते विद्या, धनार्थी लभते धनं, पुत्रार्थी लभते पुत्रान्, मोक्षार्थी लभते गतिं। जपेत् गणपति स्तोत्रं षड्भिमानसै फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्य ब्राह्मणे वेच्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। इति श्री नारद पुराणे संकष्टनाशनं गणपति स्तोत्रं सम्पूर्णं। प्रणम्य शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरन् नित्यं आयुकामार्थ सिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं ताष्टमं नवमं बालचन्द्रं च दशमं तु विनायकं एकादशं गणपतिं द्वादशं तु गजाननं द्वादशेदानि नामानि त्रिसन्ध्यं यः पठन् नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभु। विद्यार्थी लभते विद्या, धनार्थी लभते धनं, पुत्रार्थी लभते पुत्रान्, मोक्षार्थी लभते गतिं। जपेत् गणपति स्तोत्रं षड्भिमानसै फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्य ब्राह्मणे वेच्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। इति श्री नारद पुराणे संकष्टनाशनं गणपति स्तोत्रं सम्पूर्णं। प्रणम्य शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरन् नित्यं आयुकामार्थ सिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं ताष्टमं
ताष्टमम् नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशेदानि नामानि त्रिसन्ध्यं यः पठन् नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभु विद्यार्थी लभते विद्या धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्भिमानसै फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्य ब्राह्मणे वेच्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्री नारद पुराणे संकष्टनाशनं गणपति स्तोत्रं सम्पूर्णं प्रणम्य शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरन् नित्यं आयुकामार्थ सिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं ताष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशेदानि नामानि त्रिसन्ध्यं यः पठन् नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभु विद्यार्थी लभते विद्या धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्भिमानसै फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्य ब्राह्मणे वेच्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्री नारद पुराणे संकष्टनाशनं गणपति स्तोत्रं सम्पूर्णं प्रणम्य शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरन् नित्यं आयुकामार्थ सिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं ताष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशेदानि नामानि त्रिसन्ध्यं यः पठन् नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभु विद्यार्थी लभते विद्या धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्भिमानसै फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्य ब्राह्मणे वेच्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्री नारद पुराणे संकष्टनाशनं गणपति स्तोत्रं सम्पूर्णं प्रणम्य शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरन् नित्यं आयुकामार्थ सिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं ताष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशेदानि नामानि त्रिसन्ध्यं यः पठन् नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभु विद्यार्थी लभते विद्या धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्भिमानसै फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्य ब्राह्मणे वेच्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्री नारद पुराणे संकष्टनाशनं गणपति स्तोत्रं सम्पूर्णं प्रणम्य शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरन् नित्यं आयुकामार्थ सिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं ताष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशेदानि नामानि त्रिसन्ध्यं यः पठन् नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभु विद्यार्थी लभते विद्या धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्भिमानसै फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्य ब्राह्मणे वेच्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्री नारद पुराणे संकष्टनाशनं गणपति स्तोत्रं सम्पूर्णं प्रणम्य शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरन् नित्यं आयुकामार्थ सिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं ताष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशेदानि नामानि त्रिसन्ध्यं यः पठन् नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभु विद्यार्थी लभते विद्या धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी
प्राप्ति लभते गतिं जपेत् गणपति स्तोत्रं षड्भिमालसै फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्य ब्राह्मणे वेच्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्री नारद पुराणे संकष्टनाशनं गणपति स्तोत्रं सम्पूर्णम्।